भक्तामरप्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमोवितानं सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानां। ह्यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथे स्तोत्रैर्जगत्त्रितयचित्तहरैरुदारे स्तोष्ये किलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहं बालौ विहाय जलसंस्थितमिन्दुबिम्ब मन्यक इच्छति जनः सहसा ग्रहीतुम्। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमः सुरगुरप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रं को वा तरेतुमलमम्बुनिधिं भुजाभ्याम्। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रं नाभेति किं निजशिशो परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मा यत्कोकिलं किल मधु मधुरं विरौति तच्चारुचूतकलिकानिकरैकहेतु। त्वत्संस्थवेन भवसन्तति सन्निबद्धं पापं क्षणाक्षयमुपैति शरीरभाजा आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव शार्वरमन्धकारम्। मत्वेति नाथ तव संस्तवनं मयेर मारभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनीदलेषु मुक्ता फलद्युतिमुपैति ननूदबिन्दु। आस्तां तव स्तवनमस्तसमस्तदोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभिष्टुवन्त तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति। दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षुः पीत्वा पयः शशिकरद्युतिदुग्धसिन्धो क्षारं जलं जलनिधे रसितुं क इच्छे। यैषान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु तेऽप्यणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति। ये संश्रितास्त्रिजगदीश्वरनाथमेकं कस्तान् निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभि नीतं मनागपि मनो न विकारमार्गं कल्पान्तकालमरुता चलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूर कृत्स्नं जगत्त्रयमिन्दं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाश। नास्त्वं कदाचिदुपयासि न राहुगम्य सृष्टीकरोषि सहसा युगपज्जगन्ति नाबोधरोदरनिरुद्धमहाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदाना विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बम्। किं शर्वरीषु शशिना हि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रै। ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्त्वं नैवं तु काच शकले किरणाकुलेऽपि। मन्ये वरं हरिहरादय एव दृष्ट्वा दृष्टेषु येषु हृदयं त्वयि तोषमेति किं वीक्षितेन भवता भुवि येन नान्या कश्चिन्मनोहरति नाथ भवान्तरेऽपि। स्त्रीणां शतानि शतशो जनयन्ति पुत्रा नान्यासुतं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिं प्राच्येव दिग्जनयति स्फुरदं शुजालम्। त्वामापनन्ति मुनयः परमं पुमांस मादित्यवर्णममलं तमसः पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिव शिवपदस्य मुनीन्द्रपन्था। त्वामव्ययं विभुमचिद्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽपि भुवनत्रयशङ्करत्वात् धातासि धीरशिवमार्गविधेर्विधाना त्यक्त्वं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिनः भवदोधदिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषे। त्वं संश्रितो निरवकाशतया मुनीश दोषैरुपात्तविबुधाश्रयजातगर्वै स्वप्नातरेऽपि न कदाचिदपीक्षितोऽसि। उच्छैरशोकतरुसंश्रितमुन्मयूख मा भातिरूपममलं भवतो नितान्तम् स्पष्टोल्लसत्किरणमस्ततमो वितानं बिम्बं रवेरिव पयोधर पार्श्ववर्ती। सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुः कनकावदातम् बिम्बं वियद्विलसदं शूलतावितानं तुङ्गोदयादिशिरसीव सहस्ररश्मे। कुन्दावदातचलचामरचारुशोभं विभ्राजते तव वपुः कलधौतकान्तम् उद्यच्छशाङ्कशुचिनिर्झरवारिधारा मुच्छैस्तटं सुरगिरिरेरिव शान्तकौभम्। छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्छैस्थितं स्थगितभानुकरप्रतापम् मुक्ताफलप्रकरजालविवृद्धशोभम् प्रख्यापयत्रिजगतः परमेश्वरत्वम्। गम्भीरताररवपूरितदिग्विभाग त्रैलोक्यलोकशुभसङ्गमभूतिदक्ष सद्धर्मराजजयघोषणघोषकः सन् खेदुन्दुभिर्ध्वनति ते यशसः प्रवादी। मन्दारसुन्दरनमेरुसुपारिजात सन्तानकादिकुसुमोत्करवृष्टिरुद्धा गन्धोदबिन्दुशुभमन्दमरुत्रपात दिव्यादिवः पतति ते वचसां ततिर्वा। शुम्भत्प्रभावलय भूरि विभाविभोस्ते लोकत्रयद्युतिमतां द्युतिमाक्षिपन्ति प्रोद्यद्दिवाकरनिरन्तरभूरिसङ्ख्या दीप्त्या जयत्यपि निशामपि सोमसौम्या। स्वर्गापवर्गगममार्गविमार्गणेष्ठ सद्धर्मतत्त्वकथनैकपटुस्त्रीलोक्या दिव्यध्वनिर्भवति ते विषादार्थ सर्वा भाषा स्वभावपरिणामगुणप्रयोज्य। पुन्निद्रहेमनवपङ्कजपुञ्जकान्ति पर्युल्लसन्नखमयूखशिखा विरामो पादौ पदानि तव यत्र जिनेन्द्र तत्र पद्मानि तत्र विबुधा परिकल्पयन्ति। इत्थं यथा तव विभूतिरभूज्जिनेन्द्र धर्मोपदेशनविदौ न तथा परस्य यादृक्प्रभादिनकृतः प्रहतान्धकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि। श्चोत्तन्मदाविलविलोलकपोलमूला मत्तभ्रमद्भ्रमरनादविवृद्धकोपम् ऐरावताभमिभमुत्थतमापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानां। भिन्नेभकुम्भगलद्दुज्जशोणिताक्त मुक्ताफलप्रकरभूषितभूमिभाग भक्तक्रमक्रमगतं हरिणाधिपोऽपि नाक्रामतिक्रमयुगाचलसंश्रितं ते। कल्पान्तकालपवनोद्धतवह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नामकीर्तनजलं शमयत्यशेषम्। रक्तेक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फणमापतन्तं आक्रामतिक्रमयुगेण निरस्तशङ्का। त्वन्नामनागदमनि हृदयस्य पुंसा। वल्गत्तुरङ्गगजगर्जितभीमनाद माजौ बलं बलवतामपि भूपतीनाम्। उद्यद्दिवाकरमयूखशिखापविद्धम् त्वत्कीर्तिनात्तमविवाशुभिधामुपैति। कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुरयोधभीमे युद्धे जयं विजितदुर्जय जेयपक्षा त्वत्पादपङ्कजवनाश्रयिणो लभन्ते। अम्भोनिधौ क्षुभितभीषणनक्रचक्र पाठीनपीठभयदोल्वणवाडवाग्नौ रङ्गत्तरङ्गशिखरस्थितयानपात्र त्रासं विहाय भवतः स्मरणाद्व्रजन्ति। उद्भूतभीषणजलोधरभारभुग्ना शोच्यां दशामुपगताश्च्युतजीविताशा त्वत्पादपङ्कजरजोमृतदिग्धदेह मर्त्या भवन्ति मकरध्वजतुल्यरूपा। आपादकण्ठमुरुशृङ्खलवेष्टिताङ्ग गाढं बृहन्निगडकोटिनिघृष्टजङ्घा त्वन्नाममन्त्रमनिशौ मनुजाः स्मरन्ता सद्यस्वयं विगतबन्धभया भवन्ति। मत्तद्विपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारिधि महोदरबन्धनोत्थं तस्याशुनाशमुपयाति भयं भीव यस्तावकं स्तवमिमं मतिमानधीते। स्तोत्रस्रजं तव जिनेन्द्रगुणैर्निबद्धा भक्त्या मया रोचिरवर्णविचित्रपुष्पा धत्ते जनो य इह कण्ठगतामजस्रं तं मानतुङ्गमवशासमुपैति लक्ष्मी। इति मानतुङ्गाचार्यविरचितं भक्तामरस्तोत्रम्। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं श्रीवृषभतीर्थङ्कराय नमः स्वाहा। ॐ ह्रीं मम सर्वविघ्नदोषहर श्री वृषभजिनदेवाय नमः। ॐ ह्रीं अर्हं नमो अर्हन्ताणं नमो जिनाणं। ॐ ह्रां ह्रीं ह्रूं ह्रौं ह्र असि आ उस अप्रतिचक्रे फट् विचक्राय झ्रौं झ्रौं मम आत्मविद्यां रक्ष रक्ष परविद्यां छिन्द छिन्द भिन्द भिन्द हूं फट् खे खे स्वाहा।